नमो नमः। द्वादशकक्ष्यायाः ऋतिका इति संस्कृतपाठ्यपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयम् अष्टमपाठस्य तृतीयं भागं पठामः। पूर्वभागे वयं पठितवन्तः मिहिरः वराहमिहिरस्य बृहत्संहिताग्रन्थात् पृथिव्याः अन्तः कुत्र कुत्र जलं भवति इति विषयम् उक्त्वा अस्माकं ज्ञानवृद्धिं कृतवान् इति। अधुना सचिवः पुनः अग्रे किं वदति इति पश्यामः। सचिवः: शोभनं मिहिरः वस्तुतः वराहमिहिरेण स्वग्रन्थे विविधाः विषयाः वर्णिताः, यथा वृक्षायुर्वेदः, वास्तुविज्ञानं, ज्योतिषं, पशुविज्ञानम् इत्यादयः। आदौ पदानाम् अर्थम् अवलोकयामः। शोभनम् अर्थात् सुन्दरम् इत्यर्थः। मिहिरः एतत् संज्ञापदमस्ति, अर्थात् मिहिरनामकः बालकः। वस्तुतः इति अव्ययपदम् अस्ति, यथार्थतः इत्यर्थः। वराहमिहिरेण इत्यत्र वराहमिहिर इति अकारान्तपुंलिङ्गशब्दस्य तृतीया विभक्तौ एकवचनान्तं रूपम् अस्ति। वराहमिहिरद्वारा इत्यर्थः। स्वग्रन्थे इत्यत्र स्वग्रन्थ इति अकारान्तस्य पुंलिङ्गशब्दस्य सप्तमी विभक्तौ एकवचनान्तं रूपम् अस्ति। निजपुस्तके इत्यर्थः। विविधाः इत्यत्र विविध इति अकारान्तस्य पुंलिङ्गशब्दस्य प्रथमा विभक्तौ बहुवचनान्तं रूपम् अस्ति। विभिन्नाः इत्यर्थः। विषयाः इत्यत्र विषय इति अकारान्तस्य पुंलिङ्गशब्दस्य प्रथमा विभक्तौ बहुवचनान्तं रूपम् अस्ति, अर्थात् प्रसङ्गाः इति भावार्थः। अत्र विविधाः इति पदं विषयाः इति पदस्य विशेषणपदम् अस्ति। विषयाः इति विशेष्यपदम् अस्ति। वर्णिताः इत्यत्र वर्णित इति अकारान्तस्य पुंलिङ्गशब्दस्य प्रथमा विभक्तौ बहुवचनान्तं रूपम् अस्ति। उल्लिखिताः इत्यर्थः। यथा इति तुलनाद्योतकम् अथवा उदाहरणार्थकम् अव्ययपदम् अस्ति। वृक्षायुर्वेदः इत्यत्र वृक्षायुर्वेद इति अकारान्तस्य पुंलिङ्गशब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। वृक्षविज्ञानम् इत्यर्थः। वास्तुविज्ञानम् इत्यत्र वास्तुविज्ञान इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। भवनभूमिसम्बद्धशास्त्रम् इति भावार्थः। ज्योतिषम् इत्यत्र ज्योतिष इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। वेदाङ्गेषु एकम् अङ्गम् इत्यर्थः। पशुविज्ञानम् इत्यत्र पशुविज्ञान इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। पशुसम्बद्धशास्त्रम् इति भावार्थः। इत्यादयः इति आदयः इति विच्छेदः। इत्यादि इति इकारान्तस्य पुंलिङ्गशब्दस्य प्रथमा विभक्तौ बहुवचनान्तं रूपम् अस्ति। प्रभृतयः इत्यर्थः। सम्प्रति अवबोधनं कुर्मः। वर्णिताः अर्थात् वर्णनं कृतवान्। कः वर्णनं कृतवान्? वराहमिहिरः वर्णनं कृतवान्। वराहमिहिरः केषां वर्णनं कृतवान्? वराहमिहिरः विषयाणां वर्णनं कृतवान्। वराहमिहिरः कति विधानां विषयाणां वर्णनं कृतवान्? वराहमिहिरः विविधानां विषयाणां वर्णनं कृतवान्। विविधाः इत्यनेन कः आशयः अस्ति? विविधाः इत्यनेन विभिन्नाः इति आशयः अस्ति। वराहमिहिरः विविधानां विषयाणां वर्णनं कुत्र कृतवान्? वराहमिहिरः स्वग्रन्थे विविधानां विषयाणां वर्णनं कृतवान्। वराहमिहिरस्य ग्रन्थे के विषयाः वर्णिताः सन्ति? वराहमिहिरस्य ग्रन्थे वृक्षायुर्वेदः,
वास्तुविज्ञानं, ज्योतिषं, पशुविज्ञानम् इत्यादयः विषयाः वर्णिताः सन्ति। अधुना अग्रिमं वाक्यं पश्यामः। मिहिरेण बहुमूल्या सामग्री सङ्कलिता, परन्तु समयाभावात् तस्याः सर्वस्याः प्रस्तुतिः अत्र न भविष्यति। आदौ पदानाम् अर्थम् अवलोकयामः। मिहिरेण इत्यत्र मिहिर इति अकारान्तस्य पुंलिङ्गशब्दस्य तृतीया विभक्तौ एकवचनान्तं रूपम् अस्ति। मिहिरनामकेन छात्रेण इत्यर्थः। बहुमूल्या इत्यत्र बहुमूल्या इति आकारान्तस्य स्त्रीलिङ्गशब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति, अर्थात् बहुमहत्त्वपूर्णा। सामग्री इत्यत्र सामग्री इति ईकारान्तस्य स्त्रीलिङ्गशब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति, अर्थात् विभिन्नविषयसम्बद्धसूचनातत्त्वानि इत्यर्थः। सङ्कलिता इत्यत्र सङ्कलिता इति आकारान्तस्य स्त्रीलिङ्गशब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति, एकत्रिता इत्यर्थः। अत्र सङ्कलिता इति पदं सामग्री इति पदस्य विशेषणपदम् अस्ति। सामग्री इति च विशेष्यपदम् अस्ति। परन्तु इति अव्ययपदम् अस्ति। किन्तु इति भावार्थः। समयाभावात् इत्यत्र समयाभाव इति अकारान्तस्य पुंलिङ्गशब्दस्य पञ्चमी विभक्तौ एकवचनान्तं रूपम् अस्ति। समय अभाव अथवा न्यूनता कारणात् इत्यर्थः। तस्याः इत्यत्र तद् इति दकारान्तस्य सर्वनामशब्दस्य स्त्रीलिङ्गे षष्ठी विभक्तौ एकवचनान्तं रूपम् अस्ति, अर्थात् सङ्कलितसामग्र्याः। सर्वस्याः इत्यत्र सर्व इति अकारान्तस्य सर्वनामशब्दस्य स्त्रीलिङ्गे षष्ठी विभक्तौ एकवचनान्तं रूपम् अस्ति, सम्पूर्णायाः इत्यर्थः। प्रस्तुतिः इत्यत्र प्रस्तुति इति ईकारान्तस्य स्त्रीलिङ्गशब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति, उपस्थापनम् इति भावार्थः। अत्र इति स्थानबोधकम् अव्ययपदं वर्तते। अस्मिन् स्थाने इत्यर्थः। न इति निषेधात्मकम् अव्ययपदम् अस्ति। भविष्यति इत्यत्र भूधातोः लिट्लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपम् अस्ति। सम्प्रति अवबोधनं पश्यामः। सङ्कलिता अर्थात् सङ्कलनं कृतवान्। कः सङ्कलनं कृतवान्? मिहिरः सङ्कलनं कृतवान्। मिहिरः कस्याः सङ्कलनं कृतवान्? मिहिरः सामग्र्याः सङ्कलनं कृतवान्। मिहिरः कीदृश्याः सामग्र्याः सङ्कलनं कृतवान्? मिहिरः बहुमूल्यायाः सामग्र्याः सङ्कलनं कृतवान्। न भविष्यति। का न भविष्यति? प्रस्तुतिः न भविष्यति। प्रस्तुतिः इत्यनया कः आशयः अस्ति? प्रस्तुतिः इत्यनया उपस्थापनम् इति आशयः अस्ति। तस्याः इति सर्वनामपदं कस्याः कृते प्रयुक्तम्? तस्याः इति सर्वनामपदं सामग्र्याः कृते प्रयुक्तम्। कस्याः प्रस्तुतिः न भविष्यति? सामग्र्याः प्रस्तुतिः न भविष्यति। कियत्याः सामग्र्याः प्रस्तुतिः न भविष्यति? सम्पूर्णायाः सामग्र्याः प्रस्तुतिः न भविष्यति। सम्पूर्णायाः सामग्र्याः प्रस्तुतिः कुत्र न भविष्यति? सम्पूर्णायाः सामग्र्याः प्रस्तुतिः सङ्गोष्ठ्यां न भविष्यति। सम्पूर्णायाः सामग्र्याः प्रस्तुतिः सङ्गोष्ठ्यां कस्मात् कारणात् न भविष्यति? सम्पूर्णायाः सामग्र्याः प्रस्तुतिः सङ्गोष्ठ्यां समयाभावात् न भविष्यति। अधुना अग्रिमं वाक्यं पश्यन्तु। इदानीं भारती आर्यभटस्य आर्यभटेयम् इति ग्रन्थस्य वैशिष्ट्यं वर्णयिष्यति। प्रथमं पदविश्लेषणं पश्यामः। इदानीम् इति अव्ययपदम् अस्ति। अधुना इत्यर्थः। भारती
इत्यत्र भारती इति ईकारान्तस्य स्त्रीलिङ्गशब्दस्य प्रथमाविभक्तौ एकवचनान्तं रूपम् अस्ति, अर्थात् भारती नाम्नी बालिका। आर्यभटस्य इत्यत्र आर्यभट इति अकारान्तस्य पुंलिङ्गशब्दस्य षष्ठीविभक्तौ एकवचनान्तं रूपम् अस्ति। आर्यभटनाम्नः गणितज्ञस्य इत्यर्थः। आर्यभटीयम् इत्यत्र आर्यभटीय इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य प्रथमाविभक्तौ एकवचनान्तं रूपम् अस्ति। आर्यभटीयम् इति नाम ग्रन्थः इति एतत् अव्ययपदं वर्तते। ग्रन्थस्य इत्यत्र ग्रन्थ इति अकारान्तस्य पुंलिङ्गशब्दस्य षष्ठीविभक्तौ एकवचनान्तं रूपम् अस्ति, अर्थात् पुस्तकस्य। वैशिष्ट्यम् इत्यत्र वैशिष्ट्य इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य प्रथमाविभक्तौ एकवचनान्तं रूपम् अस्ति, अर्थात् विशिष्टतत्त्वानि। वर्णयिष्यति इत्यत्र वर्णधातोः लिट्लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपम् अस्ति। वर्णनं करिष्यति इत्यर्थः। अधुना भावम् अवगच्छामः। वर्णयिष्यति अर्थात् वर्णनं करिष्यति। का वर्णनं करिष्यति? भारती वर्णनं करिष्यति। भारती कस्य वर्णनं करिष्यति? भारती महत्त्वस्य वर्णनं करिष्यति। भारती कस्य महत्त्वं वर्णयिष्यति? भारती ग्रन्थस्य महत्त्वं वर्णयिष्यति। ग्रन्थस्य नाम किम् अस्ति? ग्रन्थस्य नाम आर्यभटीयम् इति अस्ति। आर्यभटीयम् इति ग्रन्थः केन लिखितः? आर्यभटीयम् इति ग्रन्थः आर्यभटेन लिखितः। अग्रिमं वाक्यं पश्यामः। भारती। वयं वर्तमानकाले सङ्गणकस्य प्रयोगं कुर्मः, परन्तु यदि आर्यभटेन शून्यस्य आविष्कारः न कृतः स्यात् तर्हि सङ्गणकभाषायाः जन्म एव न अभविष्यत्। यतः तत्र तु एकं शून्यञ्च द्वे एव सङ्ख्ये महत्त्वपूर्णे। अधुना पदानाम् अर्थं पश्यामः। वयम् इत्यत्र अस्मद् इति दकारान्तस्य सर्वनामशब्दस्य प्रथमाविभक्तौ बहुवचनान्तं रूपम् अस्ति। वयं सर्वे इति भावार्थः। वर्तमानकाले इत्यत्र वर्तमानकाल इति अकारान्तस्य पुंलिङ्गशब्दस्य सप्तमीविभक्तौ एकवचनान्तं रूपम् अस्ति। अस्मिन् समये इत्यर्थः। सङ्गणकस्य इत्यत्र सङ्गणक इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य षष्ठीविभक्तौ एकवचनान्तं रूपम् अस्ति, अर्थात् सङ्गणकनाम्नः यन्त्रस्य। प्रयोगम् इत्यत्र प्रयोग इति अकारान्तस्य पुंलिङ्गशब्दस्य द्वितीयाविभक्तौ एकवचनान्तं रूपम् अस्ति। उपयोगम् इत्यर्थः। कुर्मः इत्यत्र क्रि धातोः लट्लकारस्य उत्तमपुरुषस्य बहुवचनान्तं रूपम् अस्ति। व्यदधामः इत्यर्थः। परन्तु इति अव्ययपदं वर्तते। किन्तु इत्यर्थः। यदि इति सम्भावनात्मकम् अव्ययपदम् अस्ति। आर्यभटेन इत्यत्र आर्यभट इति अकारान्तस्य पुंलिङ्गशब्दस्य तृतीयाविभक्तौ एकवचनान्तं रूपम् अस्ति, अर्थात् आर्यभटद्वारा। शून्यस्य इत्यत्र शून्य इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य षष्ठीविभक्तौ एकवचनान्तं रूपम् अस्ति। शून्यसङ्ख्यायाः इति भावार्थः। आविष्कारः इत्यत्र आविष्कार इति अकारान्तस्य पुंलिङ्गशब्दस्य प्रथमाविभक्तौ एकवचनान्तं रूपम् अस्ति। अभिव्यक्तिः इत्यर्थः। न इति निषेधात्मकम् अव्ययपदं वर्तते। कृतः इत्यत्र क्रि धातुः क्ता प्रत्ययः कृत इति अकारान्तस्य पुंलिङ्गशब्दस्य प्रथमाविभक्तौ एकवचनान्तं रूपम् अस्ति। विहितः इत्यर्थः। स्यात् इत्यत्र असधातोः
विधिलिङ्लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपम् अस्ति, भवेत् इत्यर्थः। तर्हि इति अनद्यतनार्थकम् अव्ययपदं वर्तते। सङ्गणकभाषायाः इत्यत्र सङ्गणकभाषा इति आकारान्तस्य स्त्रीलिङ्गशब्दस्य षष्ठीविभक्तौ एकवचनान्तं रूपम् अस्ति, अर्थात् कम्प्यूटर् इति यन्त्रस्य भाषायाः। जन्म इत्यत्र जन्मन् इति नकारान्तस्य नपुंसकलिङ्गशब्दस्य प्रथमाविभक्तौ एकवचनान्तं रूपम् अस्ति, उत्पत्तिः इति भावः। एव इति निश्चयात्मकम् अव्ययपदं वर्तते। न इति निषेधात्मकम् अव्ययपदम् अस्ति, नहि इत्यर्थः। अभविष्यत् इत्यत्र भूधातोः लृङ्लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपम् अस्ति, सम्भवतः जातं भवेत् इति भावार्थः। यतः इति हेत्वर्थकम् अव्ययपदं वर्तते, यतो हि इत्यर्थः। तत्र इति अव्ययपदम् अस्ति, अर्थात् सङ्गणकभाषायाम् इति। तु इति अव्ययपदं वर्तते। एकम् इत्यत्र एक इति संख्यावाची अकारान्तस्य नपुंसकलिङ्गशब्दस्य प्रथमाविभक्तौ एकवचनान्तं रूपम् अस्ति, एक इति संख्या। शून्यम् इत्यत्र शून्य इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य प्रथमाविभक्तौ एकवचनान्तं रूपम् अस्ति, शून्य इति संख्या। च इति योगात्मकम् अव्ययपदम् अस्ति। द्वे इत्यत्र द्वि इति संख्यावाची ईकारान्तस्य नपुंसकलिङ्गशब्दस्य प्रथमाविभक्तौ द्विवचनान्तं रूपम् अस्ति, एकं शून्यं च इति संख्याद्वयम् इति भावः। एव इति अव्ययपदं वर्तते, हि इत्यर्थः। संख्ये इत्यत्र संख्या इति आकारान्तस्य स्त्रीलिङ्गशब्दस्य प्रथमाविभक्तौ द्विवचनान्तं रूपम् अस्ति, संख्याद्वयम् इति भावः। महत्त्वपूर्णे इत्यत्र महत्त्वपूर्णा इति आकारान्तस्य स्त्रीलिङ्गशब्दस्य प्रथमाविभक्तौ द्विवचनान्तं रूपम् अस्ति, विशिष्टे इति भावार्थः। सम्प्रति अवबोधनं कुर्मः। वयम् इति सर्वनामपदं केषां कृते प्रयुक्तं? वयम् इति सर्वनामपदं सर्वेषां कृते प्रयुक्तं। के कुर्वन्ति? सर्वे कुर्वन्ति। सर्वे किं कुर्वन्ति? सर्वे प्रयोगं कुर्वन्ति। सर्वे कस्य प्रयोगं कुर्वन्ति? सर्वे सङ्गणकस्य प्रयोगं कुर्वन्ति। सङ्गणकस्य इत्यनेन कः अभिप्रायः अस्ति? सङ्गणकस्य इत्यनेन कम्प्यूटर् इति अभिप्रायः अस्ति। सर्वे कदा सङ्गणकस्य प्रयोगं कुर्वन्ति? सर्वे आधुनिकसमये सङ्गणकस्य प्रयोगं कुर्वन्ति। महत्त्वपूर्णे अर्थात् विशिष्टे अथवा विशिष्टम्। सङ्गणकस्य विषये का महत्त्वपूर्णा अस्ति? सङ्गणकस्य विषये संख्या महत्त्वपूर्णा अस्ति। सङ्गणकस्य विषये के संख्ये महत्त्वपूर्णे स्तः? सङ्गणकस्य विषये एकं शून्यं च द्वे एव संख्ये महत्त्वपूर्णे स्तः। शून्यस्य आविष्कारः केन कृतः? शून्यस्य आविष्कारः आर्यभटेन कृतः। यदि आर्यभटेन शून्यस्य आविष्कारः न कृतः स्यात् तर्हि किं न अभविष्यत्? यदि आर्यभटेन शून्यस्य आविष्कारः न कृतः स्यात् तर्हि जन्म न अभविष्यत्। यदि आर्यभटेन शून्यस्य आविष्कारः न कृतः स्यात् तर्हि कस्याः जन्म न अभविष्यत्? यदि आर्यभटेन शून्यस्य आविष्कारः न कृतः स्यात् तर्हि सङ्गणकभाषायाः जन्म न अभविष्यत्। अधुना अग्रिमं वाक्यं पठामः। अपि च सूर्यं प्रति पूर्वाभिमुखा पृथिवी 65,300.25 वारं प्रतिवर्षं भ्रमति। आधुनिकैः वैज्ञानिकैरपि तथैव मन्यते। सर्वप्रथमं शब्दार्थान् पश्यामः। अपि च
द्वयमपि अव्यये स्तः। एवं च इत्यर्थः। सूर्यम् इत्यत्र सूर्य इति अकारान्तस्य पुंलिङ्गशब्दस्य द्वितीया विभक्तौ एकवचनान्तं रूपम् अस्ति। दिवाकरम् इत्यर्थः। प्रति इत्यत्र उन्मुख इति अर्थे प्रयुक्तम् अव्ययपदम् अस्ति। पूर्वाभिमुख इत्यत्र पूर्वाभिमुख इति आकारान्तस्य स्त्रीलिङ्गशब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। पूर्वदिशि मुखं यस्याः सा इत्यर्थः। पृथिवी इत्यत्र पृथिवी इति ईकारान्तस्य स्त्रीलिङ्गशब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। भूमिः इत्यर्थः। अत्र पूर्वाभिमुखा इति पदं पृथिवी इति पदस्य विशेषणपदम् अस्ति। पृथिवी इति च विशेष्यपदम् अस्ति। 65,300.25 वारम् इति आङ्ग्ले 365.25 वारम् इति अव्ययपदं वर्तते। 65,300.25 आवृत्तिः इति भावार्थः। प्रतिवर्षम् अर्थात् वर्षं वर्षं प्रति एतद् अव्ययपदं वर्तते। प्रत्येकस्मिन् वर्षे इत्यर्थः। भ्रमति इत्यत्र भ्रमधातोः लट्लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपम् अस्ति। भ्रमणं करोति इत्यर्थः। अधुना भावम् अवगच्छामः। भ्रमति अर्थात् भ्रमणं करोति। का भ्रमणं करोति? पृथिवी भ्रमणं करोति। पृथिवी कस्य भ्रमणं करोति? पृथिवी सूर्यस्य भ्रमणं करोति। कीदृशी पृथिवी सूर्यस्य भ्रमणं करोति? पूर्वाभिमुखा पृथिवी सूर्यस्य भ्रमणं करोति। पूर्वाभिमुखा इत्यनेन कः अभिप्रायः अस्ति? पूर्वाभिमुखा इत्यनेन पूर्वदिशायां मुखं यस्याः सा इति अभिप्रायः अस्ति। पूर्वाभिमुखा पृथिवी एकस्मिन् वर्षे कतिवारं सूर्यस्य भ्रमणं करोति? पूर्वाभिमुखा पृथिवी एकस्मिन् वर्षे 65,300.25 वारं सूर्यस्य भ्रमणं करोति। सूर्यं प्रति पूर्वाभिमुखा पृथिवी 65,300.25 वारं प्रतिवर्षं भ्रमति इति कुत्र लिखितम् अस्ति? सूर्यं प्रति पूर्वाभिमुखा पृथिवी 65,300.25 वारं प्रतिवर्षं भ्रमति इति आर्यभटीयम् इति ग्रन्थे लिखितम् अस्ति। मन्यते अर्थात् स्वीक्रियते अथवा स्वीकुर्वन्ति। के स्वीकुर्वन्ति? वैज्ञानिकाः स्वीकुर्वन्ति। कीदृशाः वैज्ञानिकाः स्वीकुर्वन्ति? आधुनिकाः वैज्ञानिकाः स्वीकुर्वन्ति। आधुनिकाः वैज्ञानिकाः किं स्वीकुर्वन्ति? आधुनिकाः वैज्ञानिकाः स्वीकुर्वन्ति यत् पूर्वाभिमुखा पृथिवी एकस्मिन् वर्षे 65,300.25 वारं सूर्यस्य भ्रमणं करोति इति। अग्रिमं वाक्यम् अस्ति। अपि च यथा नौकायां स्थितः मनुष्यः वृक्षादीन् पृष्ठं प्रति गच्छतः पश्यति, तथैव नक्षत्रादयः भूमध्यरेखा स्थितस्य नरस्य कृते पश्चिमं प्रति धावन्तः प्रतीयन्ते। आदौ पदविश्लेषणं कुर्मः। यथा इति उदाहरणार्थकम् अथवा तुलनात्मकम् अव्ययपदम् अस्ति। नौकायाम् इत्यत्र नौका इति आकारान्तस्य स्त्रीलिङ्गशब्दस्य सप्तमी विभक्तौ एकवचनान्तं रूपम् अस्ति। तरण्याम् इत्यर्थः। स्थितः इत्यत्र स्था इति धातुः क्ता प्रत्ययः स्थित इति अकारान्तस्य पुंलिङ्गशब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। उपस्थितः इति भावार्थः। मनुष्यः इत्यत्र मनुष्य इति अकारान्तस्य पुंलिङ्गशब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। मानवः इत्यर्थः। वृक्षादीन् इत्यत्र वृक्षादि इति इकारान्तस्य पुंलिङ्गशब्दस्य द्वितीया विभक्तौ
बहुवचनान्तं रूपम् अस्ति। पादप इत्यादीन् इत्यर्थः। पृष्ठम् इत्यत्र पृष्ठ इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य द्वितीया विभक्तौ एकवचनान्तं रूपम् अस्ति। पृष्ठभागम् इत्यर्थः। प्रति इति अव्ययपदम् अस्ति। गच्छतः इत्यत्र गम् इति धातुः शत्रिप्रत्ययः गच्छत् इति तकारान्तस्य पुंलिङ्गशब्दस्य द्वितीया विभक्तौ बहुवचनान्तं रूपम् अस्ति। गमनं कुर्वतः इत्यर्थः। अत्र गच्छतः इति पदं वृक्षादीन् इति पदस्य क्रियाविशेषणपदम् अस्ति। वृक्षादीन् इति च विशेष्यपदम् अस्ति। पश्यति इत्यत्र दृश्धातोः लट्लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपम् अस्ति। अवलोकयति इत्यर्थः। तथैव अत्र तथा एव इति विच्छेदः अस्ति। द्वयमपि अव्ययपदं स्तः। तेन प्रकारेण एव इति भावार्थः। नक्षत्रादयः इत्यत्र नक्षत्रादि इति इकारान्तस्य पुंलिङ्गशब्दस्य प्रथमाविभक्तौ बहुवचनान्तं रूपम् अस्ति। तारागण आदयः इत्यर्थः। भूमध्यरेखास्थितस्य इत्यत्र भूमध्यरेखास्थित इति अकारान्तस्य पुंलिङ्गशब्दस्य षष्ठी विभक्तौ एकवचनान्तं रूपम् अस्ति। भूमेः मध्यभागे उपस्थितस्य इत्यर्थः। नरस्य इत्यत्र नर इति अकारान्तस्य पुंलिङ्गशब्दस्य षष्ठी विभक्तौ एकवचनान्तं रूपम् अस्ति। मानवस्य इत्यर्थः। कृते इति प्रयोजनात्मकम् अव्ययपदं विद्यते। नरस्य कृते इति भावः। पश्चिमम् इत्यत्र पश्चिम इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य द्वितीया विभक्तौ एकवचनान्तं रूपम् अस्ति। पश्चिमदिशाम् इत्यर्थः। धावन्तः इत्यत्र धाव इति धातुः शत्रिप्रत्ययः धावत् इति तकारान्तस्य पुंलिङ्गशब्दस्य प्रथमा विभक्तौ बहुवचनान्तं रूपम् अस्ति। धावनं कुर्वन्तः इत्यर्थः। प्रतीयन्ते इत्यत्र प्रति उपसर्गपूर्वकस्य इणधातोः कर्मणि लट्लकारस्य प्रथमपुरुषस्य बहुवचनान्तं रूपम् अस्ति। अनुभूयन्ते इत्यर्थः। सम्प्रति अवबोधनं कुर्मः। पश्यति अर्थात् अवलोकयति। कः अवलोकयति? मनुष्यः अवलोकयति। मनुष्यः कान् अवलोकयति? मनुष्यः वृक्षादीन् अवलोकयति। कुत्र स्थितः मनुष्यः वृक्षादीन् अवलोकयति? नौकायां स्थितः मनुष्यः वृक्षादीन् अवलोकयति। गच्छतः अर्थात् गमनं कुर्वतः। नौकायां स्थितः मनुष्यः वृक्षादीन् कुत्र गच्छतः अवलोकयति? नौकायां स्थितः मनुष्यः वृक्षादीन् पृष्ठभागं प्रति गच्छतः अवलोकयति। प्रतीयन्ते अर्थात् अनुभूयन्ते इति। के अनुभूयन्ते? नक्षत्रादयः अनुभूयन्ते। नक्षत्रादयः कीदृशाः अनुभूयन्ते? नक्षत्रादयः धावन्तः अनुभूयन्ते। नक्षत्रादयः कस्य कृते धावन्तः अनुभूयन्ते? नक्षत्रादयः मानवस्य कृते धावन्तः अनुभूयन्ते। मानवस्य कृते नक्षत्रादयः किं प्रति धावन्तः अनुभूयन्ते? मानवस्य कृते नक्षत्रादयः पश्चिमं प्रति धावन्तः अनुभूयन्ते। पश्चिमम् इत्यनेन कः आशयः वर्तते? पश्चिमम् इत्यनेन पश्चिमदिशाम् इति आशयः वर्तते। कुत्र स्थितस्य मानवस्य कृते नक्षत्रादयः पश्चिमं प्रति धावन्तः अनुभूयन्ते? भूमध्यरेखास्थितस्य मानवस्य कृते नक्षत्रादयः पश्चिमं प्रति धावन्तः अनुभूयन्ते। यथा नौकायां स्थितः मनुष्यः वृक्षादीन् पृष्ठं प्रति गच्छतः अवलोकयति, तथैव के पश्चिमं प्रति धावन्तः प्रतीयन्ते? यथा नौकायां स्थितः मनुष्यः वृक्षादीन् पृष्ठं प्रति गच्छतः अवलोकयति, तथैव नक्षत्रादयः पश्चिमं प्रति धावन्तः प्रतीयन्ते। इदानीं सचिवः अग्रे वदति,
सचिवः भगवतः आर्यभटस्य महिमानं वयं जानीमः। पायि इत्यस्य मूल्यं तेनैव सर्वप्रथमं स्पष्टीकृतम्। आदौ पदानाम् अर्थं पश्यामः। भगवतः इत्यत्र भगवत् इति तकारान्तस्य पुंलिङ्गशब्दस्य षष्ठी विभक्तौ एकवचनान्तं रूपम् अस्ति। श्रीमतः इत्यर्थः। आर्यभटस्य अर्थात् आर्यभटगणितज्ञस्य इत्यर्थः। महिमानम् इत्यत्र महिमन् इति नकारान्तस्य पुंलिङ्गशब्दस्य द्वितीया विभक्तौ एकवचनान्तं रूपम् अस्ति। यशः इत्यर्थः। जानीमः इत्यत्र ज्ञाधातोः लट्लकारस्य उत्तमपुरुषस्य बहुवचनान्तं रूपम् अस्ति। अवगच्छामः इति भावार्थः। पायि इति संज्ञापदं वर्तते, अर्थात् वृत्तकेन्द्रात् परिधिपर्यन्तम् अनुपातम् इति भावार्थः। इत्यस्य अत्र इति अस्य इति विच्छेदः, अत्र यणसन्धिः वर्तते। इति एतत् अव्ययपदं वर्तते। अस्य इत्यत्र इदम् इति मकारान्तस्य सर्वनामपुंलिङ्गशब्दस्य षष्ठी विभक्तौ एकवचनान्तं रूपम् अस्ति। एतस्य इति भावार्थः। मूल्यम् इत्यत्र मूल्य इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। मानम् इति भावार्थः। तेनैव इत्यत्र तेन एव इति विच्छेदः, अत्र वृद्धिः सन्धिः वर्तते। तेन इत्यत्र तद इति दकारान्तस्य सर्वनामपुंलिङ्गशब्दस्य तृतीया विभक्तौ एकवचनान्तं रूपम् अस्ति, अर्थात् आर्यभटेन। एव इति निश्चयार्थे अव्ययपदं वर्तते। सर्वप्रथमम् इत्यत्र सर्वप्रथम इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। सर्वादौ इत्यर्थः। स्पष्टीकृतम् इत्यत्र स्पष्टीकृत इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। स्पष्टं कृतवान् इत्यर्थः। इदानीम् अवबोधनं कुर्मः। जानीमः अर्थात् अवगच्छामः। वयम् इति सर्वनामपदं केभ्यः प्रयुक्तम्? वयम् इति सर्वनामपदं सर्वेभ्यः प्रयुक्तम्। के जानन्ति? सर्वे जानन्ति। सर्वे किं जानन्ति? सर्वे यशः जानन्ति। सर्वे कस्य यशः जानन्ति? सर्वे आर्यभटस्य यशः जानन्ति। आर्यभटः कः आसीत्? आर्यभटः गणितशास्त्रस्य लेखकः आसीत्। भगवतः आर्यभटस्य महिमानं वयं जानीमः इति कः वदति? भगवतः आर्यभटस्य महिमानं वयं जानीमः इति सचिवः वदति। स्पष्टीकृतम् अर्थात् स्पष्टं कृतवान्। तेन इति सर्वनामपदं कस्य कृते प्रयुक्तम्? तेन इति सर्वनामपदम् आर्यभटस्य कृते प्रयुक्तम्। कः स्पष्टं कृतवान्? आर्यभटः स्पष्टं कृतवान्। आर्यभटः किं स्पष्टं कृतवान्? आर्यभटः मूल्यं स्पष्टं कृतवान्। मूल्यम् इत्यनेन कः अभिप्रायः अस्ति? मूल्यम् इत्यनेन मानम् इति अभिप्रायः अस्ति। आर्यभटः कस्य मूल्यं स्पष्टं कृतवान्? आर्यभटः पायि इत्यस्य मूल्यं स्पष्टं कृतवान्। पायि इत्यनेन कः अभिप्रायः अस्ति? पायि इत्यनेन वृत्तकेन्द्रात् परिधिपर्यन्तम् अनुपातम् इति अभिप्रायः अस्ति। आर्यभटः पायि इत्यस्य मूल्यं केभ्यः पूर्वं स्पष्टं कृतवान्? आर्यभटः पायि इत्यस्य मूल्यं सर्वेभ्यः पूर्वं स्पष्टं कृतवान्। अधुना अग्रिमं वाक्यं पठामः। इदानीं नागार्जुनः कौटिल्यरचितात् अर्थशास्त्रात् रसायनशास्त्रम् अधिकृत्य अस्माकं ज्ञानवृद्धिं करिष्यति। आदौ पदानाम् अर्थं पश्यामः। इदानीम्
इति वर्तमानकालबोधकम् अव्ययपदं वर्तते। अधुना इत्यर्थः। नागार्जुनः इत्यत्र नागार्जुन इति अकारान्तस्य पुंलिङ्गशब्दस्य प्रथमाविभक्तौ एकवचनान्तं रूपम् अस्ति। नागार्जुन नाम छात्रः इति भावार्थः। कौटिल्यरचितात् इत्यत्र कौटिल्यरचित इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य पञ्चमी विभक्तौ एकवचनान्तं रूपम् अस्ति। कौटिल्यकृतात् इत्यर्थः। अर्थशास्त्रात् इत्यत्र अर्थशास्त्र इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य पञ्चमी विभक्तौ एकवचनान्तं रूपम् अस्ति। वाणिज्यशास्त्रात् इत्यर्थः। अत्र कौटिल्यरचितात् इति पदम् अर्थशास्त्रात् इति पदस्य विशेषणपदम् अस्ति। अर्थशास्त्रात् इति च विशेष्यपदम् अस्ति। रसायनशास्त्रम् इत्यत्र रसायनशास्त्र इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य प्रथमाविभक्तौ एकवचनान्तं रूपम् अस्ति। अधिकृत्य इत्यत्र अधि उपसर्गपूर्वकस्य क्रीधातोः ल्यपप्रत्ययान्तस्य रूपं वर्तते। स्वीकृत्य इति भावार्थः। अस्माकम् इत्यत्र अस्मद् इति दकारान्तस्य सर्वनामशब्दस्य षष्ठी विभक्तौ बहुवचनान्तं रूपम् अस्ति। अर्थात् सर्वेषाम् इति भावार्थः। ज्ञानवृद्धिम् इत्यत्र ज्ञानवृद्धि इति इकारान्तस्य स्त्रीलिङ्गशब्दस्य द्वितीया विभक्तौ एकवचनान्तं रूपम् अस्ति। ज्ञानस्य वर्धनम् इत्यर्थः। करिष्यति इत्यत्र क्रीधातोः लिट्लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपम् अस्ति। विधास्यति इत्यर्थः। सम्प्रति अवबोधनं कुर्मः। करिष्यति अर्थात् विधास्यति। कः करिष्यति? नागार्जुनः करिष्यति। नागार्जुनः कां करिष्यति? नागार्जुनः ज्ञानवृद्धिं करिष्यति। नागार्जुनः केषां ज्ञानवृद्धिं करिष्यति? नागार्जुनः अस्माकं ज्ञानवृद्धिं करिष्यति। नागार्जुनः किम् अधिकृत्य अस्माकं ज्ञानवृद्धिं करिष्यति? नागार्जुनः रसायनशास्त्रम् अधिकृत्य अस्माकं ज्ञानवृद्धिं करिष्यति। नागार्जुनः कुतः रसायनशास्त्रं स्वीकृत्य अस्माकं ज्ञानवृद्धिं करिष्यति? नागार्जुनः अर्थशास्त्रात् रसायनशास्त्रं स्वीकृत्य अस्माकं ज्ञानवृद्धिं करिष्यति। अर्थशास्त्रस्य लेखकः कः अस्ति? अर्थशास्त्रस्य लेखकः कौटिल्यः अस्ति। कौटिल्यस्य अपरं प्रसिद्धं नाम किम् अस्ति? कौटिल्यस्य अपरं प्रसिद्धं नाम चाणक्यः इति अस्ति। अधुना अग्रिमं वाक्यं पठामः। नागार्जुनः सर्वेभ्यः नमो नमः। कौटिल्यस्य अर्थशास्त्रं तु अद्भुतः ग्रन्थः, यत्र बहवः विषयाः वर्णिताः। आदौ पदविश्लेषणं कुर्मः। नागार्जुनः इत्यत्र नागार्जुन इति अकारान्तस्य पुंलिङ्गशब्दस्य प्रथमाविभक्तौ एकवचनान्तं रूपम् अस्ति। अर्थात् नागार्जुन नाम बालकः। सर्वेभ्यः इत्यत्र सर्व इति अकारान्तस्य सर्वनामपुंलिङ्गशब्दस्य चतुर्थी विभक्तौ बहुवचनान्तं रूपम् अस्ति। उपस्थितेभ्यः इति भावार्थः। नमो नमः इति नमनार्थकम् अव्ययपदं वर्तते। वारं वारं नमामि इति भावार्थः। कौटिल्यस्य इत्यत्र कौटिल्य इति अकारान्तस्य पुंलिङ्गशब्दस्य षष्ठी विभक्तौ एकवचनान्तं रूपम् अस्ति। चाणक्यस्य इत्यर्थः। अर्थशास्त्रम् इत्यत्र अर्थशास्त्र इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य प्रथमाविभक्तौ एकवचनान्तं रूपम् अस्ति। धनसम्बद्धशास्त्रम् इत्यर्थः। तु इति अव्ययपदं वर्तते। अद्भुतः इत्यत्र अद्भुत इति अकारान्तस्य पुंलिङ्गशब्दस्य प्रथमाविभक्तौ एकवचनान्तं रूपम् अस्ति। विलक्षणः इत्यर्थः। ग्रन्थः इत्यत्र ग्रन्थ इति अकारान्तस्य पुंलिङ्गशब्दस्य
प्रथमाविभक्तौ एकवचनान्तं रूपम् अस्ति पुस्तकम् इत्यर्थः। यत्र इति अव्ययपदं वर्तते, अर्थात् यस्मिन् ग्रन्थे। बहवः इत्यत्र बहु इति उकारान्तस्य पुंलिङ्गशब्दस्य प्रथमाविभक्तौ बहुवचनान्तं रूपम् अस्ति अनेके इत्यर्थः। विषयाः इत्यत्र विषय इति अकारान्तस्य पुंलिङ्गशब्दस्य प्रथमाविभक्तौ बहुवचनान्तं रूपम् अस्ति। वर्णिताः इत्यत्र वर्णधातुः क्ता प्रत्ययः वर्णित इति अकारान्तस्य पुंलिङ्गशब्दस्य प्रथमाविभक्तौ बहुवचनान्तं रूपम् अस्ति उल्लिखिताः इत्यर्थः। इदानीम् अवबोधनं कुर्मः। नमः अर्थात् नमस्करोति। कः नमस्करोति? नागार्जुनः नमस्करोति। नागार्जुनः कान् नमस्करोति? नागार्जुनः सर्वान् नमस्करोति। वर्णिताः अर्थात् वर्णिताः सन्ति। के वर्णिताः सन्ति? विषयाः वर्णिताः सन्ति। कति विषयाः वर्णिताः सन्ति? अनेके विषयाः वर्णिताः सन्ति। यत्र इति अव्ययपदं कस्य कृते प्रयुक्तम्? यत्र इति अव्ययपदं ग्रन्थस्य कृते प्रयुक्तम्। अनेके विषयाः कुत्र वर्णिताः सन्ति? अनेके विषयाः अर्थशास्त्रनामकग्रन्थे वर्णिताः सन्ति। अर्थशास्त्रनामकग्रन्थः केन लिखितः? अर्थशास्त्रनामकग्रन्थः कौटिल्येन लिखितः। सः ग्रन्थः कीदृशः अस्ति? सः ग्रन्थः अद्भुतः अस्ति। अद्भुतः इत्यनेन कः आशयः अस्ति? अद्भुतः इत्यनेन विलक्षणः इति आशयः अस्ति। नागार्जुनः पुनः अग्रे वदति, अहं केवलं रसायनविषये किञ्चित् वक्ष्यामि। कौटिल्यः कथयति। इदानीं पदानाम् अर्थं पश्यामः। अहम् इत्यत्र अस्मद् इति दकारान्तस्य सर्वनामशब्दस्य प्रथमाविभक्तौ एकवचनान्तं रूपम् अस्ति, अर्थात् नागार्जुनः इति भावार्थः। केवलम् इति अव्ययपदं वर्तते, मात्रम् इत्यर्थः। रसायनविषये इत्यत्र रसायनविषय इति अकारान्तस्य पुंलिङ्गशब्दस्य सप्तमी विभक्तौ एकवचनान्तं रूपम् अस्ति। रसायन इति विषये इत्यर्थः। किञ्चिद् इति अव्ययपदं वर्तते, स्वल्पम् इति भावार्थः। वक्ष्यामि इत्यत्र वच् धातोः लिट्लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपम् अस्ति, वदिष्यामि इत्यर्थः। सम्प्रति भावम् अवलोकयामः। वक्ष्यामि अर्थात् वदिष्यामि। अहम् इति सर्वनामपदं कस्मै प्रयुक्तम्? अहम् इति सर्वनामपदं नागार्जुनाय प्रयुक्तम्। कः वदिष्यति? नागार्जुनः वदिष्यति। नागार्जुनः कस्मिन् विषये वदिष्यति? नागार्जुनः रसायनविषये वदिष्यति। रसायनविषये इत्यनेन कः भावः अस्ति? रसायनविषये इत्यनेन रसायनशास्त्रविषये इति भावः अस्ति। नागार्जुनः रसायनविषये कियत् वदिष्यति? नागार्जुनः रसायनविषये किञ्चित् वदिष्यति। नागार्जुनः अग्रे वदति, नातप्तं लोहं लोहेन सन्धत्ते, अतः तापनेन एव रसायनक्रिया सम्भवति। यदि स्वर्णम् अशुद्धं भवेत् तर्हि चतुर्गुणेन सीसेन शोधयेत्। इदानीं पदानाम् अर्थं पश्यामः। नातप्तम् इत्यत्र न अतप्तम् इति विच्छेदः। इत्यत्र नातप्त इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य प्रथमाविभक्तौ एकवचनान्तं रूपम् अस्ति, ऊष्मारहितम् इति भावार्थः। लोहम् इत्यत्र लोह इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य प्रथमाविभक्तौ एकवचनान्तं रूपम् अस्ति, अयः इति धातुः इत्यर्थः। लोहेन इत्यत्र लोह
इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य तृतीया विभक्तौ एकवचनान्तं रूपम् अस्ति। अयसा इत्यर्थः। सन्धत्ते इत्यत्र सम् उपसर्गपूर्वकस्य धा इति आत्मनेपदी धातोः लट्लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपम् अस्ति। संयुक्तं भवति इत्यर्थः। अतः इति अव्ययपदं वर्तते। तापनेन इत्यत्र तापन इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य तृतीया विभक्तौ एकवचनान्तं रूपम् अस्ति, अर्थात् ज्वालनेन इत्यर्थः। एव इति निश्चयार्थे अव्ययपदम् अस्ति। रसायनक्रिया इत्यत्र रसायनक्रिया इति आकारान्तस्य स्त्रीलिङ्गशब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। रसायनस्य प्रक्रिया इत्यर्थः। सम्भवति इत्यत्र सम् उपसर्गपूर्वकस्य भूधातोः लट्लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपम् अस्ति। सम्भावना अस्ति इत्यर्थः। यदि इति सम्भावनात्मकम् अव्ययपदम्। स्वर्णम् इत्यत्र स्वर्ण इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। कनकम् इत्यर्थः। अशुद्धम् इत्यत्र अशुद्ध इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य प्रथमा विभक्तौ एकवचनान्तं रूपम् अस्ति। अपरिष्कृतम् अथवा शुद्धतारहितम् इत्यर्थः। भवेत् इत्यत्र भूधातोः विधिलिङ्लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपम् अस्ति। स्यात् इत्यर्थः। तर्हि इति अव्ययपदं वर्तते। तु इति भावार्थः। चतुर्गुणेन इत्यत्र चतुर्गुण इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य तृतीया विभक्तौ एकवचनान्तं रूपम् अस्ति। चतुर्गुणितेन इति भावार्थः। सीसेन इत्यत्र सीस इति अकारान्तस्य नपुंसकलिङ्गशब्दस्य तृतीया विभक्तौ एकवचनान्तं रूपम् अस्ति। सीसा धातुना इति भावार्थः। शोधयेत् इत्यत्र शुद्धधातोः विधिलिङ्लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपम् अस्ति। शोधनं कुर्यात् इत्यर्थः। इदानीं भावार्थम् अवगच्छामः। न सन्धत्ते अर्थात् संयुक्तं न भवति। लोहं केन सह संयुक्तं न भवति? लोहं लोहेन सह संयुक्तं न भवति। कीदृशं लोहं लोहेन सह संयुक्तं न भवति? अतप्तं लोहं लोहेन सह संयुक्तं न भवति। अतप्तम् इत्यनेन कः आशयः अस्ति? अतप्तम् इत्यनेन ऊष्मारहितम् इति आशयः अस्ति। सम्भवति अर्थात् सम्पन्ना भवति। का सम्भवति? रसायनक्रिया सम्भवति। रसायनक्रिया केन एव सम्भवति? रसायनक्रिया तापनेन एव सम्भवति। शोधयेत् अर्थात् शोधनं कर्तव्यम्। कस्य शोधनं कर्तव्यम्? स्वर्णस्य शोधनं कर्तव्यम्। स्वर्णस्य शोधनं कदा कर्तव्यम्? यदा स्वर्णम् अशुद्धं स्यात् तदा स्वर्णस्य शोधनं कर्तव्यम्। स्वर्णस्य शोधनं कथं कर्तव्यम्? स्वर्णस्य शोधनं चतुर्गुणेन सीसेन कर्तव्यम्। चतुर्गुणेन इत्यनेन कः आशयः अस्ति? चतुर्गुणेन इत्यनेन चतुर्गुणाधिक्येन इति आशयः अस्ति। मित्राणि, एतावता वयं ऋतिका संस्कृतपाठ्यपुस्तकस्य अष्टमपाठस्य तृतीयं भागं पठितवन्तः। अग्रिमे भागे पुनः मिलामः। धन्यवादः।